साधनाध्याये कथमं मुख्यतमं मन्यते भवान् प्रथमं तदंतर प्रतिपत्तौ रमहति संपरिष्वक्तः प्रश्न निरूपणाभ्याम इति तदेव विव्रियतां विव्रियतां जीवः पूर्व देहं विहाय देहांतरं प्रतिपद्यते इत्येतत् अवगतम् सकिं भूत सूक्ष्मे हि संपरिष्वक्तो गच्छति आहोस्वित असंपरिष्वक्तः इति चिन्त्यते तदंतर प्रतिपत्तौ देहांतर प्रतिपत्तौ भूत सूक्ष्मे हि संपरिष्वक्ता रमहति गच्छति इति कुतः प्रश्न निरूपणाभ्याम तथा हि प्रश्नः वेत्था यथा पंचम्यामाहुता वापः पुरुष वचसो भवन्ति इति निरूपणञ्च प्रतिवचनञ्च इति तु पंचम्यामाहुता वापः पुरुष वचसो भवन्ति इति भवतु भवतु आपः पुरुष वचसो भवन्ति इत्यादि प्रश्न निरूपणाभ्याम केवलाभिरद्भिः परिश्वत्तो गच्छति इति गम्यति न तु सर्वै भूत सूक्ष्मैः बाणम् एताम् शंकाम् निवारयितुमेव हि उत्तरम् सूत्र षट्कम् त्रयात्मकत्वात्तु भूयस्त्वात् इत्यादिकम् असौ वावलोको गौतमाग्निः तस्यादित्य एव समित रश्मयो धूमः अहरर्चिः चंद्रमा अंगाराः नक्षत्राणि विस्फुलिंगाः तस्मिन्ने तस्मिन्नग्नौ देवा श्रद्धां जुह्वति तस्या आहुते सोमो राजा संभवति पर्जन्यो वाव गौतमाग्निः तस्य वायुरेव समित अभ्रं धूमः विद्युदर्चिः अशनिरङ्गाराः प्रादुनयो विस्फुलिङ्गाः तस्मिन्ने तस्मिन्नग्नौ देवाः सोमं राजानं जुह्वति तस्या आहुतेर्वर्षं सम्भवति पृथिवीवाव गौतमाग्निः तस्या संवत्सर एव समित आकाशो धूमः रात्रिरर्चिः दिशोऽङ्गाराः अवान्तर दिशो विस्फुलिङ्गाः तस्मिन्ने तस्मिन्नग्नौ देवा वर्षं जुह्वति तस्या आहुतेरन्नं सम्भवति पुरुषो वाव गौतमाग्निः तस्य वागेव समित प्राणो धूमः जिह्वार्चिः चक्षुरङ्गाराः श्रोत्रं विस्फुलिङ्गाः तस्मिन्ने तस्मिन्नग्नौ देवा अन्नं जुह्वति तस्या आहुतेः रेतः सम्भवति योषा वाव गौतमाग्निः तस्या उपस्थ एव समित उपमन्त्रयते स धूमः योनिरर्चिः यदन्तः करोति तेऽङ्गाराः अभिनन्दा विस्फुलिङ्गाः तस्मिन्ने तस्मिन्नग्नौ देवा रेतो जुह्वति तस्या आहुतेर्गर्भः सम्भवति इति तु पञ्चम्यामाहुता वापः पुरुषवचसो भवन्तीति स उल्बावृतो गर्भो दश वा नव वा मासानन्तः शयित्वा यावद्वा अथ जायते स जातो यावदायुषं जीवति तं प्रेतं दिष्टमितोऽग्नय एव हरन्ति यत एवेतो यतः सम्भूतो भवति